व्यामुतते नमः जाते रुद्रशिवा तनूरघोरा पापकासनीतयानस्तन्वासन्तमया गिरिसन्ता विचाकसे जामिकुं गिरिसन्तः से विवर्गस्तवे शिवां गिरित्रतां कुरु मामाहि पुंसे पुरुगं जगत शिवेन वचसा त्वा गिरिसाक्षावदामसि जतानः सुमिजगतिक्ष्मगो सुमना असत अधिवोचति दिवक्ता प्रथमो दैव्यो विगग अहिं सर्वाजं वय सर्वाशयातु धान्यो धराचिः पराशुभ अस्तौ च साम्रौ अरुण उतपघो सुमङ्गलः जय शैनगो रुद्रा अभितो दिक्षसिताः सात्रसो वैकाकुङ्गडयीमहे असौ चौ वसत्सर्पतनीलग्रीव विलोहितः उपैनङ्गोपा अदृशन्नदृशन्नुतहार्यः सशिष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सात्राज्ञाय मीलुके अथो ये असुतवानो हम देव्यो करन्नमः प्रमुञ्च धन्वनसुभयोरात्म्योर्जमायासते हस्तैकवः पराता भगवो वप विजन्धनो कपदिनो विशल्यो बाणवा उत अन्येषन्न सजायि खवा पुरसिनि गङ्गदीः जाते हेतिर्मेरुष्टमाते बभूवते धनो तयास्मान् विस्तुतमग्निमया परिभुज परिजे धन्वनो हेतिरस्मान् विलोक्तुरिसवतः अतो जायितुरिसवारे अस्मन्निधेहि कम्मा अवतति धनुष्टगो साग्राग्यसते गुदे निशीर्य सल्यानां मुकाशिवो नः सुमना भव नमस्त आयुधाय नातताय विष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्मने मानो महान्तमुतमानो अर्भकं मानौ क्षन्तमुतमानौ जिडं मानो पदे पितरं मोतमातरं मानः प्रियास्तन्नो रुद्ररीरिका मानस्तोकेतनै मान आयुक्मानो गोपमानो सुरेकुरीरिका मानो वीरानुतभामिनो बधैरस्मन्तः शतमित्वा हवामहे नमो हरिः ओं मानित्रावसानेन तराजराजो ननादढक्कां नवपञ्चवारम् उत्तर्तुकामासनकातसिद्धाने तद्विमर्शे शिवसूत्रजालम् धातुसूत्रगणोडादवक्लिङ्गानुशासनमागमप्रत्ययदेशागमप्रत्ययदेशा हरिः ओं मा सहस्रशीलिका पुरुषा सहस्राक्षः सहस्रपादः शभौमिको सर्वतिस्मितवात्यतिशतसाङ्गूलं मा पुरुषये वीडगो सर्वं यद्भूतां यज्ञभाव्यां मा भूतामृततमशेषानो जगन्नीनातिरोहति एतावान् महिमातो जायास्य पौरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादो दौतैपुरुषः पादोऽस्य यावत् पुनः ततो विक्रमं विक्रामशासनानसनि अवीजतोऽभिराजयाय तद्विराजो अधिपुरुषः स जातो अतिरिच्यत पश्चात् भूमिमतो पुरः तस्माज्ज्ञाय सर्वभूतः संवृतं मृगराज्यां शिखरे वायव्या नारण्याग्राम्यस्य चेतस्माज्ज्ञा सर्वभूतः ऋचः सामान्यजिग्निरे छन्दागुंसिजिग्निरे तस्मादेतस्मादजायत तस्मात् स्वा अजायन्त चेटे चोभयादतः गावो हजिग्निरे तस्मात् जाता अजावयः तं जग्नां बरैः प्रौक्षन् पुरुषन् जातमग्रतः तेन देवा अययन्त साध्यारिकयस्य चेतत्पुरुषं व्यतधो कतिरा विकल्पयन् मुखं किमस्यासीत् किं बाहु किमोरोपादाौ चेत् ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु ततस्य वैश्यः पद्व्याकुंसोत्रो अजायत चन्द्रमा मनसो जातचक्षुः सूर्यो अजायत श्रोत्राद्वायुष प्राणस्य मुखादग्नि अजायत नाभ्या आसीदन्तरिक्षगुं शीर्ष्णो दिवो समवर्ततात् पृथिव्यां भूमिदृशः श्रोत्रात् तथा लोकाः अकल्पयन्ना चतुर्गेण विघातीवाचिग्नमतान्वादपसन्तो श्यासीताचङ्ग्रेक्मैतमः शरद्धविः सप्तास्यासनपरिहयत्रिः सप्तमिदाः कृताः दैवाचित्यन्तन्वानापधनन् पुरुषं वसोम्माचतीनेकमयजन्तदेवा स्थानि धर्माणि प्रथमन्यासन्नादेयनाकं महिमानः सचन्द्रेन्द्रपूर्वेशाद्याः सन्तु देवाः। ॐ नमः पार्वतीपतये हर हर महादेव।